श्रीनारायणाष्टोत्तरशतनामस्तोत्रम्। श्रीगणेशाय नमः। नारायणाय सुरमण्डनमण्डनाय नारायणाय सकलस्थितिकारणाय नारायणाय भवभीतिनिवारणाय नारायणाय प्रभवाय नमो नमस्ते। नारायणाय शतचन्द्रनिभाननाय नारायणाय मणिकुण्डलधारणाय नारायणाय निजभक्तपरायणाय नारायणाय सुभगाय नमो नमस्ते। नारायणाय सुरलोकप्रपोषकाय नारायणाय खलदुष्टविनाशकाय नारायणाय दितिपुत्रविमर्दनाय नारायणाय सुलभाय नमो नमस्ते। नारायणाय रविमण्डलसंस्थिताय नारायणाय परमार्थप्रदर्शनाय नारायणाय अतुलाय अतीन्द्रियाय नारायणाय विरजाय नमो नमस्ते। नारायणाय रमणाय रमावराय नारायणाय रसिकाय रसोत्सुकाय नारायणाय रजोवर्जितनिर्मलाय नारायणाय वरदाय नमो नमस्ते। नारायणाय वरदाय मुरोत्तमाय नारायणाय अखिलान्तरसंस्थिताय नारायणाय भयशोकविवर्जिताय नारायणाय प्रबलाय नमो नमस्ते। नारायणाय निगमाय निरञ्जनाय नारायणाय च हराय नरोत्तमाय नारायणाय कटिसूत्रविभूषणाय नारायणाय हरये महते नमस्ते। वारायणाय कटकाङ्गदभूषणाय नारायणाय मणिकौस्तुभशोभनाय नारायणाय तुलमौक्तिकभूषणाय नारायणाय च यमाय नमो नमस्ते। नारायणाय रविकोटिप्रतापनाय नारायणाय शशिकोटिसुशीतलाय नारायणाय यमकोटिदुरासदाय नारायणाय करुणाय नमो नमस्ते। नारायणाय मुकुटोज्ज्वलसोज्ज्वलाय नारायणाय मणिनूपुरभूषणाय नारायणाय ज्वलिताग्निशिखप्रभाय नारायणाय हरये गुरवे नमस्ते। नारायणाय दशकण्ठविमर्दनाय नारायणाय विनतात्मजवाहनाय नारायणाय मणिकौस्तुभभूषणाय नारायणाय परमाय नमो नमस्ते। नारायणाय विदुराय च माधवाय नारायणाय कमठाय महीधराय नारायणाय उरगाधिपपञ्चकाय नारायणाय विरजा पतये नारायणाय रविकोटिसमाम्बराय नारायणाय च हराय मनोहराय नारायणाय निजधर्मप्रतिष्ठिताय नारायणाय च मखाय नमो नमस्ते। नारायणाय भवरोगरसायनाय नारायणाय शिवचापप्रतोट्टनाय नारायणाय निजवानरजीवनाय नारायणाय सुभजाय नमो नमस्ते। नारायणाय सुरथाय सुहृच्छ्रिताय नारायणाय कुशलाय धुरन्धराय नारायणाय गजपाशविमोक्षणाय नारायणाय जनकाय नमो नमस्ते। नारायणाय निजभृत्यप्रपोषकाय नारायणाय शरणागतपञ्जराय नारायणाय पुरुषाय पुरातनाय नारायणाय सुपथाय नमो नमस्ते। नारायणाय मणिश्वासनसंस्थिताय नारायणाय सतवीर्यसताननाय नारायणाय पवनाय च केशवाय नारायणाय रविभाय नमो नमस्ते। श्रियः पतिर्यज्ञपतिः प्रजापतिर्धियां पतिर्लोकपतिर्धरापतिः पतिर्गतिश्चान्धकविष्णिशात्वतां प्रसीदतां मे भगवान् सतां पतिः। त्रिभुवनकमलं तमालवर्णं रविकरगौरवराम्बरं दधाने वपुर्लककुलावृतान्ननाब्जं विजयसखेरतिरस्तु मे नवध्या। अष्टोत्तराधिकशतानि सुकोमलानि नामानि ये सुकृतिनः सततं स्मरन्ते तेनैकजन्मकृतपापचयाद्विमुक्ता नारायणे व्यवहितां गतिमाप्नुवन्ते। श्रीगणेशाय नमः। अथ श्री लक्ष्मीनारायणाष्टोत्तरशतनामस्तोत्रम्। श्रीर्विष्णुः कमलासारङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहु क्षीराब्धितनयाच्युतः इन्दिरा पुण्डरीकाक्षा रमा गरुडवाहनः भार्गवीशेषपर्यङ्को विशालाक्षी जनार्दनः। स्वर्णाङ्गी वरदो देवी हरिरिन्दुमुखी प्रभुः सुन्दरी नरकध्वंसी लोकमाता मुरान्तकः। भक्तप्रिया दानवारिः अम्बिका मधुसूदनः वैष्णवी देवकी पुत्रो रुक्मिणी केशिमर्दनः वरलक्ष्मी जगन्नाथः कीरवाणी हलायुधः नित्या सत्यव्रतो गौरी सौरिः कान्ता सुरेश्वरः नारायणी हृषीकेशः पद्महस्ता त्रिविक्रमः माधवी पद्मनाभश्च स्वर्णवर्णा निरीश्वरः सती पीताम्बरः शान्ता वनमाली क्षमानघः जयप्रदा बलिध्वंसी वसुधा पुरुषोत्तमः राज्यप्रदाखिलाधारो माया कंसविदारणः महेश्वरी महादेवो परमा पुण्यविग्रह रमा मुकुन्दः सुमुखी मुचुकुन्दवरप्रदः वेदवेद्याब्धिजा माता सुरूपार्केन्दुलोचनः पुण्याङ्गना पुण्यपादो पावनी पुण्यकीर्तनः विश्वप्रिया विश्वनाथो वाग्रूपी वासवानुजः सरस्वती स्वर्णगर्भो गायत्री गोपिकाप्रियः यज्ञरूपा यज्ञभोक्ता भक्ताभीष्टप्रदा गुरुः स्तोत्रक्रिया स्तोत्रकारः सुकुमारी सुवर्णकः मानिनी मन्दरधरो सावित्री जन्मवर्जितः मन्त्रगोप्त्री महेश्वासो योगिनी योगवल्लभः जयप्रदा जयकरः रक्षित्री सर्वरक्षकः अष्टोत्तरशतं नाम्नां लक्ष्म्या नारायणस्य च यः पठेत् प्रातरुत्थाय सर्वदा विजयी भवेत्। हरिः ओम्। नमस्ते गणपतये। तमेवं प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यम्। ऋतं वच्मि, सत्यं वच्मि, अवक्तं माम अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् औपश्चात्तात् औपुरस्तात्तात् अवचोत्तरात्तात् अवदक्षिणात्तात् अवचोध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः, त्वमानन्दमयस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते, सर्वं जगदिदं त्वत्तिष्ठति, सर्वं जगदिदं त्वयि लयमेष्यति, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं कालत्रयातीतः, त्वं देहत्रयातीतः, त्वं मूलाधारस्थोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम। गणादिं पूर्वमुच्चार्य वरणादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपम्। गकारः पूर्वरूपम्, अकारो मध्यमरूपम्, अनुस्वारश्चान्तरूपम्, बिन्दुरुत्तररूपम्, नादः सन्धानं, संहिता सन्धिः। शैषा गणेशविद्या गणकऋषिः निश्चितगायत्री छन्दः श्रीमहागणपतिर्देवता। ॐ गं गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणाम् अभयं वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितां भक्तानुकम्पिनं देवं जगत्कारणमच्युताम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदरायेकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतत् अथर्वशिरो यो धीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्बाध्यते स सर्वतः सुखमेधते स पञ्चमहापातकोत्पातकात् प्रमुच्यते। सायं मधीयानो दिवस्कृतं पापं नाशयति प्रातर्धीयानो रात्रिकृतं पापं नाशयति। सायं प्रातः प्रयुञ्जानो अपापो भवति धर्मार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षम् शिष्याय न देयम् यो यदि मोहादाशयति स पापीयान् भवति। सहर्षावर्तनाद्यं यं कामम् अधीते तं तमनेन साधयेत्। अनेन गणपतिमभिखिञ्चति स वाग्मी भवति। चतुर्थ्या वनस्पति स विद्यावान् भवति इत्य अथर्णवाक्यं ब्रह्माद्याचरणं विद्यात् न बिभेति कदाचनेति। यो दूर्वाङ्कुरैर्यजति स वैष्णवोपमो भवति। यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति। यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति। यः साज्यसमृद्धिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यक् ग्राहित्वा सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जपत्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते महापापात् प्रमुच्यते महादोषात् प्रमुच्यते। स सर्वविद् भवति स सर्वविद् भवति य एवं वेद। ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्जयत्राः स्थिरैरङ्गे तुष्टुवागुं सस्तनूभिर्वशेमहि देवहितं जदायुः। नारायणाय सुरमण्डनमण्डनाय नारायणाय सकलस्थितिकारणाय नारायणाय भवभीतिनिवारणाय नारायणाय प्रभवाय नमो नमस्ते। नारायणाय शतचन्द्रनिभाननाय नारायणाय मणिकुण्डलधारणाय नारायणाय निजभक्तपरायणाय नारायणाय सुभगाय नमो नमस्ते। नारायणाय सुरलोकप्रपोषकाय नारायणाय खलदुष्टविनाशकाय नारायणाय दितिपुत्रविमर्दनाय नारायणाय सुलभाय नमो नमस्ते। नारायणाय रविमण्डलसंस्थिताय नारायणाय परमार्थप्रदर्शनाय नारायणाय अतुलाय अतीन्द्रयाय नारायणाय विरजाय नमो नमस्ते। नारायणाय रमणाय रमावराय नारायणाय रसिकाय रसोत्सुकाय नारायणाय रजोवर्जितनिर्मलाय नारायणाय वरदाय नमो नमस्ते। नारायणाय वरदाय मुरोत्तमाय नारायणाय अखिलान्तरसंस्थिताय नारायणाय भयशोकविवर्जिताय नारायणाय प्रबलाय नमो नमस्ते। नारायणाय निगमाय निरञ्जनाय नारायणाय च हराय नरोत्तमाय नारायणाय कटिसूत्रविभूषणाय नारायणाय हरये महते नमस्ते। वारायणाय कटकाङ्गदभूषणाय नारायणाय मणिकौस्तुभशोभनाय नारायणाय तुलमौक्तिकभूषणाय नारायणाय च यमाय नमो नमस्ते। नारायणाय रविकोटिप्रतापनाय नारायणाय शशिकोटिसुशीतलाय नारायणाय यमकोटिदुरासदाय नारायणाय करुणाय नमो नमस्ते। नारायणाय मुकुटोज्ज्वलसोज्ज्वलाय नारायणाय मणिनूपुरभूषणाय नारायणाय ज्वलिताग्निशिखप्रभाय नारायणाय हरये गुरवे नमस्ते। नारायणाय दशकण्ठविमर्दनाय नारायणाय विनतात्मजवाहनाय नारायणाय मणिकौस्तुभभूषणाय नारायणाय परमाय नमो नमस्ते। नारायणाय विदुराय च माधवाय नारायणाय कमठाय महीधराय नारायणाय उरगाधिपपञ्चकाय नारायणाय विरजा पतये नारायणाय रविकोटिसमाम्बराय नारायणाय च हराय मनोहराय नारायणाय निजधर्मप्रतिष्ठिताय नारायणाय च मखाय नमो नमस्ते। नारायणाय भवरोगरसायनाय नारायणाय शिवचापप्रतोट्टनाय नारायणाय निजवानरजीवनाय नारायणाय शुभजाय नमो नमस्ते। नारायणाय सुरथाय सुहृच्छदाय। चिच्छ्रिताय नारायणाय कुशलाय धुरन्धराय नारायणाय गजपाशविमोक्षणाय नारायणाय जनकाय नमो नमस्ते। नारायणाय निजभृत्यप्रपोषकाय नारायणाय शरणागतपञ्जराय नारायणाय पुरुषाय पुरातनाय नारायणाय सुपथाय नमो नमस्ते। नारायणाय मणिश्वासनसंस्थिताय नारायणाय सतवीर्यसताननाय नारायणाय पवनाय च केशवाय नारायणाय रविभाय नमो नमस्ते। श्रियः पतिर्यज्ञपतिः प्रजापतिर्धियां पतिर्लोकपतिर्धरापतिः पतिर्गतिश्चान्धकविष्णिशात्वतां प्रसीदतां मे भगवान् सतां पतिः। त्रिभुवनकमलं तमालवर्णं रविकरगौरवराम्बरं दधाने वपुर्लककुलावृतान्ननाब्जं विजयसखेरतिरस्तु मे नवध्या। अष्टोत्तराधिकशतानि सुकोमलानि नामानि ये सुकृतिनः सततं स्मरन्ते तेनैकजन्मकृतपापचयाद् विमुक्ता नारायणे व्यवहितां गतिमाप्नुवन्ते। श्रीगणेशाय नमः। अथ श्री लक्ष्मीनारायणाष्टोत्तरशतनामस्तोत्रम्। श्रीर्विष्णुः कमलासारङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहु क्षीराब्धितनयाच्युतः इन्दिरा पुण्डरीकाक्ष रमा गरुडवाहनः भार्गवीशेषपर्यङ्को विशालाक्षी जनार्दनः। स्वर्णाङ्गी वरदो देवी हरिरिन्दुमुखी प्रभुः सुन्दरी नरकध्वंसी लोकमाता मुरान्तकः। भक्तप्रियादानवारिः अम्बिका मधुसूदनः वैष्णवी देवकी पुत्रो रुक्मिणी केशिमर्दनः। वरलक्ष्मी जगन्नाथः कीरवाणी हलायुधः नित्या सत्यव्रतो गौरी सौरिः कान्ता सुरेश्वरः। नारायणी हृषीकेशः पद्महस्ता त्रिविक्रमः माधवी पद्मनाभश्च स्वर्णवर्णा निरीश्वरः। सती पीताम्बरः शान्ता वनमाली क्षमानघः जयप्रदा बलिध्वंसी वसुधा पुरुषोत्तमः। राज्यप्रदाखिलाधारो माया कंसविदारणः महेश्वरी महादेवो परमा पुण्यविग्रह। रमा मुकुन्दः सुमुखी मुचुकुन्द वरप्रदः वेदवेद्याब्धिजा माता सुरूपार्केन्दुलोचनः। पुण्याङ्गना पुण्यपादो पावनी पुण्यकीर्तनः विश्वप्रिया विश्वनाथो वाग्रूपी वासवानुजः। सरस्वती स्वर्णगर्भो गायत्री गोपिकाप्रियः। यज्ञरूपा यज्ञभोक्ता भक्ताभीष्टप्रदा गुरुः। स्तोत्रक्रिया स्तोत्रकारः सुकुमारे सुवर्णकः। मानिनी मन्दरधरो सावित्री जन्मवर्जितः। मन्त्रगोप्त्री महेश्वासो योगिनी योगवल्लभः। जयप्रदा जयकरः रक्षित्री सर्वरक्षकः। अष्टोत्तरशतं नाम्नां लक्ष्म्या नारायणस्य च यः पठेत् प्रातरुत्थाय सर्वदा विजयी भवेत्। हरिः ओम्। नमस्ते गणपतये। तमेवं प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यम्। ऋतं वच्मि, सत्यं वच्मि, अवक्तं माम अवक्तारम् अवसोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् औपश्चात्तात औपुरस्तात्तात अवचोत्तरात्तात अवदक्षिणात्तात अवचोध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात। त्वं वाङ्मयस्त्वं चिन्मयः, त्वमानन्दमयस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते, सर्वं जगदिदं त्वत्तिष्ठति, सर्वं जगदिदं त्वयि लयमेष्यति, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं कालत्रयातीतः, त्वं देहत्रयातीतः, त्वं मूलाधारस्थोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपम्। गकारः पूर्वरूपम्, अकारो मध्यमरूपम्, अनुस्वारश्चान्तरूपम्, बिन्दुरुत्तररूपम्, नादः सन्धानं, संहिता सन्धिः, सैषा गणेशविद्या। गणकऋषिः, निश्चित गायत्री छन्दः, श्रीमहागणपतिर्देवता। ॐ गं गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितां भक्तानुकम्पिनं देवं जगत्कारणमच्युतम्। आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम्। एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये, नमो गणपतये, नमः प्रमथपतये, नमस्तेऽस्तु लम्बोदरायेकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतत् अथर्वशिरो यो धीते स ब्रह्म भूयाय कल्पते, स सर्वविघ्नैर्बाध्यते, स सर्वतः सुखमेधते, स पञ्चमहापातकोत्पातकात् प्रमुच्यते। सायम् अधीयानो दिवस्कृतं पापं नाशयति। प्रातरधीयानो रात्रिकृतं पापं नाशयति। सायं प्रातः प्रयुञ्जानो अपापो भवति। धर्मार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षम् अशिष्याय न देयम्। यो यदि मोहादाशयति स पापीयान् भवति। सहर्षावर्तनाद्यं यं कामम् अधीते तं तमनेन साधयेत्। अनेन गणपतिमभिखिञ्चति स वाग्मी भवति। चतुर्थ्या वनस्पति स विद्यावान् भवति। इत्य अथर्णवाक्यम् ब्रह्माद्याचरणं विद्यात् न बिभेति कदाचनेति। यो दूर्वाङ्कुरैर्यजति स वैष्णवोपमो भवति। यो लाजैर्यजति स यशोवान् भवति। स मेधावान् भवति। यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति। यः साज्यसमृद्धिर्यजति स सर्वं लभते। स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यक् ग्राहित्वा सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जपत्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते। महापापात् प्रमुच्यते। महादोषात् प्रमुच्यते। स सर्वविद् भवति। स सर्वविद् भवति। य एवं वेद। ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्जयत्राः स्थिरैरङ्गे तुष्टुवागुं सस्तनोभिर्वशेमहि देवहितं जदायुः। नारायणाय सुरमण्डनमण्डनाय नारायणाय सकलस्थितिकारणाय नारायणाय भवभीतिनिवारणाय नारायणाय प्रभवाय नमो नमस्ते। नारायणाय सतचन्द्रनिभाननाय नारायणाय मणिकुण्डलधारणाय नारायणाय निजभक्तपरायणाय नारायणाय सुभगाय नमो नमस्ते। नारायणाय सुरलोकप्रपोषकाय नारायणाय खलदुष्टविनाशकाय नारायणाय दितिपुत्रविमर्दनाय नारायणाय सुलभाय नमो नमस्ते। नारायणाय रविमण्डलसंस्थिताय नारायणाय परमार्थप्रदर्शनाय नारायणाय अतुलाय अतीन्द्रयाय नारायणाय विरजाय नमो नमस्ते। नारायणाय रमणाय रमावराय नारायणाय रसिकाय रसोत्सुकाय नारायणाय रजोवर्जितनिर्मलाय नारायणाय वरदाय नमो नमस्ते। नारायणाय वरदाय मुरोत्तमाय नारायणाय अखिलान्तरसंस्थिताय नारायणाय भयशोकविवर्जिताय नारायणाय प्रबलाय नमो नमस्ते। नारायणाय निगमाय निरञ्जनाय नारायणाय च हराय नरोत्तमाय नारायणाय कटिसूत्रविभूषणाय नारायणाय हरये महते नमस्ते। वारायणाय कटकाङ्गदभूषणाय नारायणाय मणिकौस्तुभशोभनाय नारायणाय तुलमौक्तिकभूषणाय नारायणाय च यमाय नमो नमस्ते। नारायणाय रविकोटिप्रतापनाय नारायणाय शशिकोटिसुशीतलाय नारायणाय यमकोटिदुरासदाय नारायणाय करुणाय नमो नमस्ते। नारायणाय मुकुटोज्ज्वलसोज्ज्वलाय नारायणाय मणिनूपुरभूषणाय नारायणाय ज्वलिताग्निशिखप्रभाय नारायणाय हरये गुरवे नमस्ते। नारायणाय दशकण्ठविमर्दनाय नारायणाय विनतात्मजवाहनाय नारायणाय मणिकौस्तुभभूषणाय नारायणाय परमाय नमो नमस्ते। नारायणाय विदुराय च माधवाय नारायणाय कमठाय महीधराय नारायणाय उरगाधिपपञ्चकाय नारायणाय विरजा पतये नारायणाय रविकोटिसमाम्बराय नारायणाय च हराय मनोहराय नारायणाय निजधर्मप्रतिष्ठिताय नारायणाय च मखाय नमो नमस्ते। नारायणाय भवरोगरसायनाय नारायणाय शिवचापप्रतोट्टनाय नारायणाय निजवानरजीवनाय नारायणाय सुभजाय नमो नमस्ते। नारायणाय सुरथाय सुहृच्छ्रिताय नारायणाय कुशलाय धुरन्धराय नारायणाय गजपाशविमोक्षणाय नारायणाय जनकाय नमो नमस्ते। नारायणाय निजभृत्यप्रपोषकाय नारायणाय शरणागतपञ्जराय नारायणाय पुरुषाय पुरातनाय नारायणाय सुपथाय नमो नमस्ते। नारायणाय मणिश्वासनसंस्थिताय नारायणाय सतवीर्यसताननाय नारायणाय पवनाय च केशवाय नारायणाय रविभाय नमो नमस्ते। श्रियः पतिर्यज्ञपतिः प्रजापतिर्धियां पतिर्लोकपतिर्धरापतिः पतिर्गतिश्चान्धकविष्णिशात्वतां प्रसीदतां मे भगवान् सतां पते। त्रिभुवनकमलं तमालवर्णं रविकरगौरवराम्बरं दधाने वपुर्लककुलावृतान्ननाब्जं विजयसखेरतिरस्तु मे नवद्या। अष्टोत्तराधिकशतानि सुकोमलानि नामानि ये सुकृतिनः सततं स्मरन्ते तेनैकजन्मकृतपापचयाद् विमुक्ता नारायणे व्यवहितां गतिमाप्नुवन्ते। श्रीगणेशाय नमः। अथ श्री लक्ष्मीनारायणाष्टोत्तरशतनामस्तोत्रम्। श्रीर्विष्णुः कमलासारङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहु श्रीराब्धे तनयाच्युतः। इन्दिरा पुण्डरीकाक्षा रमा गरुडवाहनः भार्गवीशेषपर्यङ्को विशालाक्षी जनार्दनः। स्वर्णाङ्गी वरदो देवी हरिरिन्दुमुखी प्रभुः सुन्दरी नरकध्वंसी लोकमाता मुरान्तकः। भक्तप्रियादानवारिः अम्बिका मधुसूदनः वैष्णवी देवकी पुत्रो रुक्मिणी केशिमर्दनः। वरलक्ष्मी जगन्नाथः कीरवाणी हलायुधः नित्या सत्यव्रतो गौरी सौरिः कान्तासुरेश्वरः। नारायणी हृषीकेशः पद्महस्ता त्रिविक्रमः माधवी पद्मनाभश्च स्वर्णवर्णा निरीश्वरः। सती पीताम्बरः शान्ता वनमाली क्षमानघः जयप्रदा बलिध्वंसी वसुधा पुरुषोत्तमः। राज्यप्रदाखिलाधारो माया कंसविदारणः महेश्वरी महादेवो परमा पुण्यविग्रह। रमा मुकुन्दः सुमुखी मुचुकुन्द वरप्रदः वेदवेद्याब्धिजा माता सुरूपार्केन्दुलोचनः। पुण्याङ्गना पुण्यपादो पावनी पुण्यकीर्तनः विश्वप्रिया विश्वनाथो वाग्रूपी वासवानुजः। सरस्वती स्वर्णगर्भो गायत्री गोपिकाप्रियः यज्ञरूपा यज्ञभोक्ता भक्ताभीष्टप्रदा गुरुः। स्तोत्रक्रिया स्तोत्रकारः सुकुमारी सुवर्णकः मानिनी मन्दरधरो सावित्री जन्मवर्जितः। मन्त्रगोप्त्री महेश्वासो योगिनी योगवल्लभः जयप्रदा जयकरः रक्षित्री सर्वरक्षकः। अष्टोत्तरशतं नाम्नां लक्ष्म्या नारायणस्य च यः पठेत् प्रातरुत्थाय सर्वदा विजयी भवेत्। हरिः ओम्। नमस्ते गणपतये। तमेवं प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि सत्यं वच्मि अवक्तं माम अवक्तारम् अवसोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् औपश्चात्तात औपुरस्तात्तात। अवचोत्तरात्तात अवदक्षिणात्तात अवचोध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं देहत्रयातीतः त्वं मूलाधारस्थोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपम्। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् संहिता सन्धिः शैषा गणेशविद्या गणकऋषिः निश्चितगायत्री छन्दः श्रीमहागणपतिर्देवता। ॐ गं गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम्। एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः। नमो भ्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदरायेकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतत् अथर्वशिरो यो धीते स ब्रह्म भूयाय कल्पते स सर्वविघ्नैर्बाध्यते स सर्वतः सुखमेधते स पञ्चमहापातकोत्पातकात् प्रमुच्यते। सायं मधीयानो दिवस्कृतं पापं नाशयति प्रातर्धीयानो रात्रिकृतं पापं नाशयति। सायं प्रातः प्रयुञ्जानो अपापो भवति धर्मार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षं शिष्याय न देयम् यो यदि मोहादाशयति स पापीयान् भवति। सहर्षावर्तनाद्यं यं कामम् अधीते तं तमनेन साधयेत्। अनेन गणपतिमभिखिञ्चति स वाग्मी भवति। चतुर्थ्या वनस्पति स विद्यावान् भवति इत्य अथर्णवाक्यं ब्रह्माद्याचरणं विद्यात् न बिभेति कदाचनेति। यो दूर्वाङ्कुरैर्यजति स वैष्णवोपमो भवति। यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति। यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति। यः साज्यसमृद्धिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यक् ग्राहित्वा सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जपत्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते महापापात् प्रमुच्यते। महादोषात् प्रमुच्यते। स सर्वविद्भवति, स सर्वविद्भवति। य एवं वेद। ॐ भद्रं कर्णेभिः शृणुयाम देवा, भद्रं पश्येमाशविर्जयत्राः, स्थिरैरङ्गे तुष्टुवागुं सस्तनो भृवशेमहि देवहितं जदायुः।